श्रीमद्भागवते महापुराणे पंचमस्कन्धे अथ अष्टादशोऽध्यायः। श्रीशुक उवाच तथा च भद्रश्रवाणाम धर्मसुतस्तत्कुलपतयः पुरुषा भद्राश्ववर्षे साक्षात् भगवतो वासुदेवस्य प्रियां तनुं धर्ममयीं हयशीर्षाभिधानां परमेण समाधिना सन्निधाप्येदमभिगृह्णन्त उपधावन्ति। भद्रश्रवस ओचुः ओं नमो भगवते धर्मायात्मविशोधनाय नम इति। अहो विचित्रं भगवद्विचेष्टितं घ्नन्तं जनोऽयं हि मिषन्न पश्यति ध्यायन्न सद्यर्हि विकर्मसेवित्वं निर्हृत्य पुत्रं पितरं जिजीविषति। वदन्ति विश्वं कवयस्मनश्वरं पश्यन्ति चाध्यात्मविदो विपश्चितः तथापि मुह्यन्ति तवाजमायया सुविस्मितं कृत्यमजं नतोऽस्मितं विश्वोद्भवस्थाननिरोधकर्मते ह्यकर्तुरङ्गीकृतमप्यपावृतः युक्तं न चित्रं त्वयि कार्यकारणे सर्वात्मनि व्यतिरिक्ते च वस्तुतः वेदान् युगान्ते तमसा तिरस्कृतान् रसातलाद्यो नृतुरङ्गविग्रहः प्रत्याददेवी कवयेभियाचते तस्मै नमस्ते अवितथे हिताय इति। हरिवर्षे चापि भगवान् नरहरिरूपेणास्ते तद्रूपग्रहणनिमित्तम् उत्तरत्राभिधास्ये। तद्दयितं रूपं महापुरुषगुणभाजनो महाभागवतो दैत्यदानवकुलतीर्थीकरणशीलाचरितः प्रह्लादो अव्यवधानन्यभक्तियोगेन सह तद्वर्षपुरुषैरुपास्ते इदं चोदाहरति। ओं नमो भगवते नरसिंहाय नमस्तेजस्तेजसे आविराविर्भव वज्रणख वज्रदंष्ट्रकर्माशयान् रन्धय रन्धय तमोग्रसग्रस ओं स्वाहा। अभयमभयमात्मनि भूयिष्ठा ओं क्षरौं स्वस्त्यस्तु विश्वस्य खलः प्रसीदतां ध्यायन्तु भूतानि शिवं मिथो धिया मनश्च भद्रं भजता दधोक्षजे आवेश्यतां नो मतिरप्यहैतुकी मागारदारात्मजवित्तबन्धुषो संगो यदि स्यात् भगवत्प्रियेषु नः यः प्राणवृत्त्या परितुष्ट आत्मवान् सिद्ध्यत्यदूरान्न तथेन्द्रियप्रियः यत्सङ्गलब्धं निजवीर्यवैभवं तीर्थं मुहुः संस्पृशतां हि मानसं हरत्यजोऽन्तःश्रुतभिर्गतोऽङ्गजं को वै न सेवेत मुकुन्दविक्रमं यस्यास्ति भक्तिर्भगवत्यकिञ्चना सर्वैर्गुणैस्तत्र समासते सुराः हरावभक्तस्य कुतो महद्गुणा मनोरथेनासति धावतो बहिः हरिर्हि साक्षात् भगवान् शरीरिणाम् आत्मा झषाणामिव तोयमीप्सितं हित्वा महास्तं यदि सज्जते गृहे तदा महत्त्वं वयसा दम्पतीनां तस्माद्रजो रागविषादमन्युमानस्पृहा भयदैन्याधिमूलं हित्वा गृहं संसृतिचक्रवालं नृसिंहपादं भजता कुतो भयमिति। केतुमालेऽपि भगवान् कामदेवस्वरूपेण लक्ष्म्याः प्रियजकीर्षया प्रजापतेर्दुहितॄणां पुत्राणां तद्वर्षपतीनां पुरुषायुषाहोरात्रपरिसङ्ख्यानानां यासां गर्भा महापुरुषमहास्त्रतेजसोद्वेजितमनसां विध्वस्ताप्यसवः संवत्सरां ते विनिपतन्ति अतीव सुललितगतिविलासविलसितरुचिरहासलेशावलोकलीलया किञ्चिदुत्तम्भितसुन्दरभ्रूमण्डल सुभगवदनारविन्दश्रिया रमां रमयन् इन्द्रियाणि रमयते तद्भगवतो मायामयं रूपं परमसमाधियोगेन रमादेवी संवत्सरस्य रात्रिषु प्रजापतेर्दुहितृभिः उपेताः च तद्भर्तृभिरुपास्ते इदं चोदाहरति। ॐ ह्रां ह्रीं ह्रूं ॐ नमो भगवते हृषीकेशाय सर्वगुणविशेषैः विलक्षितात्मने आकूतीनां चित्तीनां चेतसां विशेषाणां चाधिपतये षोडशकलाय छन्दोमयायान्नमयायामृतमयाय सर्वमयाय सहसे ओजसे बलाय कान्ताय कामाय नमस्ते उभयत्र भूयात्। स्त्रियो वर्तैस्त्वा हृषिकेश्वरं स्वतो ह्याराध्यलोके पतिमाशासतेऽन्यं तासां न ते वै परिपान्त्यपत्यं
प्रियं धनायूंषि यतो स्वतन्त्राः स वै पतिः स्यादकुतो भयस्वयं समन्ततः पाति भयातुरं जनं स एक एवेतरथामिथो भयं नैवात्मलाभादधिमन्यते परं या तस्य ते पादसरोरुहार्हणं निकामयेत्साखिलकामलम्पटा तदेव रासीप्सितमीप्सितोऽर्चितो यद्भग्नयाज्ञा भगवन् प्रतप्यते मत्प्राप्तये अजेषसुरासुरादयः तप्यन्त उग्रं तप ऐन्द्रिये धियः ऋते भवत्पादपरायणान्न मां विन्दन्त्यहं त्वद्धृतया यतोजित सत्वं ममाप्यच्युतशीर्ष्णिवन्दितं कराम्बुजं यत्त्वदधायि सात्वतां बिभर्षि मां लक्ष्मवरेण्यमायया क ईश्वरस्येहितुमूहितुं विभुरिति रम्यके च भगवतः प्रियतमं मात्स्यमवताररूपं तद्वर्षपुरुषस्य मनोक्प्राक् प्रदर्शितं स इदानीमपि महता भक्तियोगेनाराधयतीदं चोदाहरति। ॐ नमो भगवते मुख्यतमाय नमः सत्त्वाय प्राणाय उजसे सहसे बलाय महामत्स्याय नम इति अन्तर्बहिश्चाखिललोकपालकैः अदृष्टरूपो विचरस्युरुस्वनः स ईश्वरस्त्वं य इदं वशे नयन्नाम्ना यथा दारुमयीं नरस्त्रियं यं लोकपालाः किल मत्सरज्वरा हित्वा यतन्तोऽपि पृथक् समेत्य च पातुं न शेकुर्द्विपदश्चतुष्पदः सरीसृपं स्थाणुयिदत्र दृश्यते भवान् युगान्तार्णव ऊर्मिमालिनी क्षोणीमिमामोषधिवीरुधां निधिं मया सहोरुक्रमतेज ओजसा तस्मै जगत्प्राणगणात्मने नम इति हिरण्मयेऽपि भगवान् निवसति कूर्मतनुं बिभ्राणः तस्य तत्प्रियतमां तनुम् अर्यमा सह वर्षपुरुषैः पितृगणाधिपतिरुपधावति मन्त्रमिमं चानुजपति। ॐ नमो भगवते अकूपाराय सर्वसत्त्वगुणविशेषणाय अनुपलक्षितस्थानाय नमो वर्ष्मणे नमो भूम्ने नमो नमोवस्थानाय नमस्ते यद्रूपमेदन्निजमाययार्पितम् अर्थस्वरूपं बहुरूपरूपितं संख्यानयस्यास्य यथोपलम्भनात् तस्मै नमस्ते व्यपदेशरूपिणे जरायुजं स्वेदयमण्डजोद्भिदं चराचरं देवर्षिपितृभूतमैन्द्रियं द्यौःखं क्षितिशैलसरित्समुद्र द्विपर्ग्रहक्षेत्यभिधेय एकः यस्मिन्नसङ्ख्येयविशेषनामरूपाकृतौ कविभिः कल्पितेयं सङ्ख्यायया तत्त्वदृशापनीयते तस्मै नमः साङ्ख्यनिदर्शनाय ते इति। उत्तरेषु च कुरुषु भगवान् यज्ञपुरुषः कृतवराहरूप आस्ते तं तु देवी हैषाभूः सह कुरुभिः अस्खलितभक्तियोगेनोपधावति इमां च परमामुपनिषदम् आवर्तयति। ॐ नमो भगवते मन्त्रतत्त्वलिङ्गाय यज्ञक्रतवे महाध्वरावयवाय महापुरुषाय नमः कर्मशुक्लाय त्रियुगाय नमस्ते यस्य स्वरूपं कवयो विपश्चितो गुणेषु दारुष्विव जातवेदसं मथ्नन्ति मथ्ना मनसादिदृक्षवो गूढं क्रियार्थैर्नम एरितात्मने द्रव्यक्रिया हेत्वयनेशकर्तृभिः मायागुणैर्वस्तुनिरीक्षितात्मने अन्वीक्षयाङ्गातिशयात्मबुद्धिभिः निरस्तमायाकृतये नमो नमः करोति विश्वस्थितिसंयमोदयम् यस्येप्सितुं नेप्सितुमीक्षितुर्गुणैः माया यथायो भ्रमते तदाश्रयं ग्राव्णो नमस्ते गुणकर्मसाक्षिणे प्रमथ्य दैत्यं प्रतिवारणं मृधे यो मां रसाया जगदादिसूकरः कृत्वाग्रदंष्ट्रे निरगादुदन्वतः क्रीडन्निवेभः प्रणतास्मितं विभुमिति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे अष्टादशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।